प्राणयः शान्तिः वनस्पतयः शान्तिः विश्वे देवा शान्तिः ब्रह्मा शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव जतो जतः समीहसे ततो अभयं कुरु शरणं कुरु प्रजाभ्यो अभयं नः पशुभ्यः सुशान्तिर्भवतु सर्वाष्ट शान्तिर्भवतु। श्रीमन्महागणाधिगणपतये नमः नमः। उमा महेश्वराभ्यां नमः नमः। वाणिभ्यां नमः। ओम श्रीवात्साभ्यां नमः ओम अस्तादेवताभ्यो नमः ओम मूलदेवताभ्यो नमः ओम रामदेवताभ्यो नमः ओम सर्वदेवेभ्यो नमः ओम सर्वदामेभ्यो नमः ओम श्रीदेवोदेशैतायः श्रीमन्महागणाधिपतये नमः। तदेव लग्नं सुदिनां तदेव